नमस्तानम्रेभ्यः स्तनगरिमगर्वेण गुरुणा दधानेभ्यश्चूडभरणममृतस्यन्ति शिशिरं सदा वास्तवेभ्यः सुविधभुवि कम्पख्यसरिते यशो व्यापरेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ति काचिन्मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ति चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चीर्निलयनारोत्सङ्ग श्रीमन्मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्मितरुचिषुतुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानङ्ग्रा स्तबकयितुमेकांक्षिततरुं दृशामैसनीनां सुकृतफलपाण्डित्यगरिमा कृपाधाराद्रोणी कृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्चीलीलापरिचयवती पर्वतसुता गिरां देवी देवी गिरिशपरतन्त्र विजयते।